मे सूर्यता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सति च मे सपीति च मे रसिश्च मे वृषिश्च मे ज्येष्ठं च महोदयं च मे जगदेन कल्पन्तं पञ्चनद्या सरस्वतीमपि यान्ति सस्रोतसा सरस्वती तु पञ्चदासु देशे भवत्सरिता मयोदधि गतं चैव मधुज शर्करायुतं पञ्चामृतं मया नीतं स्नानार्थं प्रतिगृह्यताम् तन्त्रेण पञ्चामृतस्नानं समर्पयामि। महाकालेश्वराय नमः, ज्योतिस्वरूपाय नमः, साम्ब सदाशिवाय नमो नमः। एकदन्तेन पञ्चामृतस्नानं समर्पयामि। पञ्चामृतस्नानान्तरेण शुद्धोदकस्नानं ॐ तीर्थानि प्रचरन्ति देहाः